वेल्कम टू ईपीजी पाठशाला ईपीजी पाठशालायाः कृते हार्दं स्वागतं ब्रूमः। अद्य नवान्निकमहाभाष्यस्य सप्तमे आह्निके मिदचोन्त्यात्परहितसूत्रे अनवयवत्वपक्षविचारः इत्यंशमाश्रित्य पाठः प्रचलिष्यते। अस्य पाठस्य मुख्याः अंशाः भवन्ति यथा अनवयवत्व परादित्व पूर्वान्तत्वरूपपक्षत्रय संभवः इत्युक्ते मिदचोन्त्यात्परहितसूत्रे त्रयाणां पक्षाणां संभवो अस्ति। अयं मित् यः आगमः भवति सः कस्यापि इत्युक्ते पूर्वस्यापि अवयवः, अयं पूर्वस्यापि अवयवः न भवति परस्यापि अवयवः न भवति, किन्तु उभयोरपि अनवयवः इत्येकः पक्षः। न तथा परः यः शब्दः अस्ति तस्य आद्यवयवः भवति इति द्वितीयः पक्षः। न तथा पूर्वं यः शब्दः श्रूयते तस्य अन्तः भवति इति हेतोः पूर्वान्तत्वरूपपक्षः इति पक्षत्रयसम्भवो अस्ति। अतः एतेषां त्रयाणामपि पक्षाणां भाष्ये विस्तरेण विचारः कृतः। आदौ अनवयवत्वपक्षः स्वीकृतः। अनवयवत्वपक्षं स्वीकुर्मः इत्युक्ते ईषदपि प्रयोजनं नास्ति, दोषाः एव सन्ति, ते च दोषाः भवन्ति षड्। कथम् इत्युक्ते आद्यः दोषः कुण्डानि इत्यादौ दीर्घः न प्राप्नोति। यदि अयं नुमागमः अनवयवः भवति चेत् दीर्घः न सिद्ध्यति। एवं ताता द्वितीय दोषः ताता पिण्डानाम् इत्यादौ नकारस्य लोपः न सिद्ध्यति। तानि इत्यत्र तानि पिण्डानां वस्तुतः लौकिकप्रयोगः। तत्र वैदिकप्रयोगे तु ताता पिण्ड इत्युक्ते नकारस्य लोपः इष्टः, किन्तु अनवयवत्वपक्षे नुमागमस्य अनवयवत्वपक्षे सः लोपः न सिद्ध्यति इति द्वितीयः दोषः। एवं सर्वाणि ज्योतींषि इति अत्र सर्वस्य सुपि इति सूत्रेण सर्वशब्दस्य आदुदात्तस्वरः इष्टः, सः न सिद्ध्यति अनवयत्वपक्षे। एवं चतुर्थः दोषः माशवापाणि इत्यादौ अनवयत्वपक्षे नत्वं न सिद्ध्यति। तथा पञ्चमः दोषः वहन्लिहः इत्यत्र हकारोत्तरवर्तिनः मकारस्य स्थाने अनुस्वारः इष्टः, किन्तु अत्र आगमस्य अनवयत्वपक्षे अनुस्वारः न सिद्ध्यति। षष्ठः दोषः त्रपुणी नाम त्रपुणी उकारान्त नपुंसकलिङ्गोऽयं त्रपुशब्दः, तत्र द्विवचने त्रपुणी इत्यादौ आगमस्य अनवयत्वपक्षे शीभावः न सिद्ध्यति इत्येवं मुख्यांशाः अस्मिन् पाठे विचारयिष्यन्ते। अस्य पाठस्य उपोद्घातत्वेन रूपेण किञ्चिदेव प्रस्तूयते। मिदचोन्त्यात्परः इति सूत्रं षष्ठीस्थानयोगा इति सूत्रस्य तथा प्रत्ययः परश्च इति सूत्रानुसारेण प्राप्तस्य प्रत्ययपरत्वस्य च अपवादः अयं विधिः इति पूर्वं पठितम्। एवं असंभवे एव बाधकत्वमिति नास्ति, सत्यपि संभवे बाधनं भवति इत्यंशः दधिब्राह्मणेभ्यो दीयतां तक्रं कौण्डिन्याय इति लौकिकस्य नियमस्य दृष्टान्तस्य स्वीकारेण सत्यपि संभवे बाधनं भवति इति सिद्धान्तः अस्ति इत्यंशः प्रतिपादितः। एवं मस्जेर्मित् अनुषङ्गसंयोगादि लोपार्थम् इति वार्तिकम् आवश्यकं केवलं यथा तथं सूत्रस्य अंगीकारे मिदचोन्त्यात्परे सूत्रस्य अंगीकारे
मग्नः मग्नवान् मङ्क्ता मङ्क्तुं मङ्क्तव्यम् इत्यादि रूपेण सिद्ध्यन्ते हेतोः इदं वार्तिकम् आवश्यकम् इति तत्र उक्त्वा अस्मिन्नेव प्रसङ्गे भरूजा मरीचयः रूपद्वय साधनार्थं भर्ज्यमर्ज्योश्च इति वार्तिकम् आवश्यकमिति वार्तिकारेण यद्यपि पठितं वार्तिकं किन्तु तच्च वार्तिकं प्रत्याख्यातं कुतः इत्युक्ते भरूजा इति शब्दस्य अङ्गुल्यादिगणे निपातनात् एवं मरीचि इति शब्दस्य बाह्वादिगणे निपातनात् च निपातनादि सिद्धत्वात् तत्सिद्ध्यर्थं वार्तिकमनावश्यकम् इति प्रत्याख्यातम् इत्येवमाद्याः अंशाः पूर्वतने पाठे अधीताः सम्प्रति अयं मिदागमः नाम मिदचोन्त्यात् परहितनियमानुसारेण यत्र यत्र मिदागमः विधीयते सः किम् अनवयवः भवति उत परस्य आद्यवयवो भवति अथवा पूर्वस्य अन्तावयवो भवति वा इति प्रश्नः तत्र यदि अनवयवत्वं तर्हि के दोषाः सम्भवन्ति इत्येवमाद्याः अत्र विस्तरेण विचार्यन्ते भाष्ये एवं शङ्का कृता किं पुनरयं पूर्वान्तः आहोस्वित् परादिः आहोस्वित् अभक्तः इति नाम मिदचोन्त्यात् परहित नियमानुसारेण विधीयमानः मित् पूर्वान्तः भवति वा परादिर्वा अभक्तो वा इति तत्र प्रश्नः कृतः भोः भवता तु पक्षत्रये शङ्का प्रदर्श्यते कथं पक्षत्रयस्य सम्भवः इति वदतु इति कथं वा पूर्वान्तः स्यात् कथं वा परादिः कथं वा भक्तः इति तेन उक्तं किमपि नास्ति आद्यन्तौ टकितौ इति सूत्रं तस्मात् सूत्रात् यदि केवलम् अन्तशब्दस्यैव अनुवृत्तिः तदानीं पूर्वान्तत्वपक्षः सिद्ध्यति अन्तपदं नानुवर्तते यदि आदि स्वरितः प्रतिज्ञाबलात् पूर्वस्मिन् पाठे उक्तं यदि आदिः इति पदस्य अनुवृत्तिः स्वीक्रियते चेत् ततः परादित्वपक्षः सिद्ध्यति अथ उभयं निवृत्तं नाम आदिशब्दस्याप्यनुवृत्तिर्नास्ति अन्तशब्दस्याप्यनुवृत्तिर्नास्ति चेत् तदानीम् अभक्तः इति अभक्तो नाम अनवयवः इत्यर्थः कुतः न भक्तः अभक्तः नाम भक्तशब्दार्थः ज्ञायते चेत् अभक्तशब्दार्थः कः इति अस्मिन् वार्तिके अत्र भाष्ये भक्तशब्दः लौकिके यः भक्तः भवति नाम हरिभक्तः शिवभक्तः इत्यादि दुर्गाभक्तः तद्रीत्या न अत्र भक्तः नाम अवयवः इत्यर्थः एतावत् किं जातम् अभक्तः नाम अनवयवः इति कुत्रापि भक्तशब्दः अवयववाचित्वेन प्रसिद्धः अस्ति वा इति चेत् लोके तु भक्तशब्दः अवयववाचित्वेन न प्रसिद्धः किन्तु साम आकम् इति सूत्रे भाष्ये भगवता पतञ्जलिना एका पंक्तिः विरचिता कथम् आमोऽयं सुट् भक्तः आम ग्रहणेन ग्राहिष्यते इति नाम साम आकम् इत्युक्ते सुडागमसहितस्य आम प्रत्ययस्य स्थाने आकम् आदेशो भवति इति यथा युष्माकम् अस्माकम् इति एतत् सूत्रव्याख्यानावसरे भगवता भाष्यकृता प्रोक्तम् आमः इत्युक्ते आम प्रत्ययस्य भक्तः नाम अवयवः अयं सुटु पश्यन्तु भक्तः नाम अवयवः अयं सुटु आम ग्रहणेन ग्राहिष्यते यदागम न्यायेन इति भवतु एतावता
भक्तशब्दः अवयववाचकः इत्यत्र प्रमाणं किम् इत्युक्ते साम आकमितसूत्रभाष्यस्थ पङ्क्तिः प्रमाणम् इति वक्तुं शक्यते। एतावता किं जातं, किमयं पूर्वान्तो वा परादिर्वा अनवयव कथम् अयम् एतत् पक्षत्रयसम्भवः इत्युक्ते केवलम् अनुवृत्त्या तद्राहित्येन च। पूर्वशब्दस्य अनुवृत्त्या पूर्वान्तत्वपक्षः, परशब्दस्य अनुवृत्त्या परादित्वपक्षः, उभयोरपि यदि नानुवृत्तिः तर्हि अनवयत्वपक्षः इति वक्तुं शक्यते इति। यदि अभक्तः, पूर्वमेव मया उक्तम् उपोद्घातकथनवेळे, अनवयवत्वपक्षे प्रयोजनं किमपि नास्ति, केवलं दोषाः एव सन्ति। अनेनैव ज्ञातुं शक्यते अयं पक्षः त्यक्तुं शक्यः, शक्यः किं त्यक्तः एव। यदि अभक्तः नाम बिदागमः यत्र कुत्रापि अनवयवः भवति चेत्, नाम पूर्वस्यापि अवयवः न भवति, नाम अन्तावयवोऽपि न भवति, आद्यवयोऽपि न भवति चेत्, अनवयवः भवति चेत् दीर्घत्वं न प्राप्नोति, यथा कुण्डानि वनानि इति। अत्र एवं प्रक्रिया, यद्यपि वनानि प्रक्रिया पूर्वमुक्ता, किन्तु सम्प्रति एतद्रीत्या प्रक्रिया विचारणीया। प्रक्रिया समाना। कुण्ड इति प्रातिपदिकं, प्रथमा विभक्ति बहुवचने जस् प्रत्ययः, अयं कुण्डशब्दः नपुंसकलिङ्गे वर्तते, अतः जस् शोषिः क्लीबादङ्गात् परयोः अनयोः जस् शिस् इत्यनयोः स्थाने शि आदेशः इति। तत्र शकारस्य लशक्वतद्धिति सूत्रेण संज्ञा तस्लोपित लोपः, कुण्ड इति वर्तते। शि सर्वनामस्थानम् इति सूत्रेण शि इत्यादेशस्य सर्वनामस्थानसंज्ञा वर्तते। यदा वर्तते नपुंसकस्य झलचः, झलन्तस्य अजन्तस्य च क्लीबस्य नुम् आगमः स्यात् सर्वनामस्थाने परे। सर्वनामस्थानं नाम शी प्रत्ययः अत्र परः अस्ति। कुण्ड अथवा वन इति शब्दः अजन्तः अस्ति इति हेतोः नुम् आगमः अत्र क्रियते। इदानीम् अत्र एतद्भाष्यरीत्या अनवयत्वपक्षे विचारणीयः। नुमागमः जातः। अयं नुम् पूर्वान्तोऽपि न भवति, परादिश्च न भवति इत्युक्ते मध्ये तिष्ठति। कस्यापि अयम् अवयवः नास्ति, स्वतन्त्रः अभक्तः कस्यापि अवयवः नास्ति इत्युच्यते चेत्, तर्हि यदि पूर्वान्तत्वपक्षः स्वीक्रियते चेत् कुण्डा इति पूर्वं यत् प्रातिपदिकं तस्य अवयवः इति स्वीक्रियते चेत् सर्वनामस्थाने चासंबुद्धौ नान्तस्य, सूत्रार्थं पश्यन्तु, नकारान्तस्य उपधायाः दीर्घः स्यात्, असंबुद्धौ सर्वनामस्थाने सूत्रेण दीर्घः वक्तुं शक्यते। किन्तु अयं तु अनवयवः, कुण्ड इत्यस्य अवयवः नास्ति इति हेतोः इदानीं किं जातं, कुण्ड इति प्रातिपदिकस्य शि इति प्रत्ययस्य च मध्ये व्यवधान अस्ति नकारः इति हेतोः, अयं नुमागम इति हेतोः अत्र दीर्घो न स्यात्। भाष्यकारैः उक्तं नोपधायाः सर्वनामस्थाने चासंबुद्धि दीर्घत्वं न प्राप्नोति इति। नाम नोपधायाः इति सूत्रे अनुवर्तमाने सर्वनामस्थाने चासंबुद्धौ इति सूत्रेण यः दीर्घः विहितः सः दीर्घः न प्राप्नोति इति अत्र आशयः। एतावता किं जातम्, अनवयवत्वपक्षे आद्यः दोषः उक्तः दीर्घो न स्यात्। इदानीं द्वितीयः दोषः अस्ति, न लोप, न लोपश्च न सिद्ध्यति। अग्ने त्रीते वाजिना त्रिशधस्था तातापिण्डानां न लोपः प्रातिपदिकान्तस्य न लोपो न प्राप्नोति। अत्र अयञ्च मन्त्रः भवति। अग्ने, हे अग्ने, त्रीते वाजिना त्रिशधस्था तातापिण्डानाम्। अत्र त्रि इति शब्दः श्रूयते, ता इति शब्दः श्रूयते। नाम
अग्ने त्रीते वाजनात्रीशधस्थ त्रीणि त्रीणि इति लौकिके प्रयोगे भवति। तानि तानि एवं वाजिनानि इति। कथम् एकत्र पश्यामः, इतत्र प्रक्रिया ज्ञास्यते। इकारान्तः नपुंसकलिङ्गः त्रिशब्दः, तस्मात् त्रिशब्दोऽयं नित्यं बहुवचनान्तः जस् प्रत्ययः पूर्वोक्तरीत्या शी आदेशे कृते त्रि इ श्री सर्वनामस्थानम् अजन्तत्वात् नपुंसकस्य झलचैतन्यमागमो भवति। त्रीन् न पूर्वान्तत्वपक्षे मया उच्यते। त्रीन् इ सर्वनामस्थाने जासुबुधसूत्रणबुधायः इकारस्य दीर्घे त्रीन् इ अट्कुप् सूत्रेणत्वे कृते त्रीणि इति रूपं लोके। एवं ज्ञानं ज्ञाने ज्ञानानि इति वद वाजिनं वाजने वाजनानि, अत्रापि पूर्वदेव प्रक्रिया। वाजने अजन्तशब्दः नुमागमः अन्तावयः भवति चेत् वाजिनानि। ताता पिण्डानाम् अत्र ताता इत्यत्र तद् इति प्रातिपदिकं नपुंसकलिङ्ग दकारान्त नपुंसकलिङ्गः तद् शब्दः प्रथमा बहुवचने पूर्ववत् तद् जस् जस्य शोषिः तद् इ। इदानीं त्यदादीनाम् अह त्यदादीनाम् अन्त्यस्य अकारादेशस्य त अ अधोगुणसूत्रेण पररूपं भवति। अपदान्तस्य अकारस्य गुणे परतः पररूपम् एकादेशः स्यात्। त इ इति स्थिते नपुंसकस्य झलचः अजन्तत्वात् नुमागमे कृते तन् इ सर्वनामस्थाने च समुदपदाः दीर्घे कृते तानि तानि इति लोके रूपम्। अत्र किं कृतं, वेदे नलोपः कृतः सर्वत्रापि। त्रीणि इत्यत्र यः नुमागमः, तान् इत्यत्र यः नुमागमः, वाजन् इत्यत्र यः नुमागमः, तत्र यः नाम नुम् इत्युक्ते नकारः यः वर्तते तस्य लोपः कृतः। अयं लोपः न प्राप्नोति न सिद्ध्यति अनवयत्वपक्षे। कथम् इत्युक्ते पूर्वोक्तया रीत्या किञ्चित् वैदिकी प्रक्रिया किञ्चित् भिन्ना। त्रि जस् इत्यत्र जस्य शोषिः त्रि इ शेषच्छन्दसि बहुलम् इति सूत्रेण शि प्रत्ययस्य तत्र लोपः भवति। इदानीं प्रत्ययलोपे प्रत्ययलक्ष्यम् इति विचिन्त्य नुमागमं कुर्मः। त्रिन् पूर्वोक्तरीत्या सर्वनामस्थाने च समुधः दीर्घे कृते त्रीन् इति। इदानीं नलोपः प्रागसूत्रेण नकारस्य लोपे सति त्रि इति भवति। एतावत् तत्र किं जातं, वैदिके प्रयोगे जस् स्थाने प्रवृत्तस्य शी इत्यस्य लोपः जातः। एवं नुम् आगमः इत्युक्ते यः नकारः वर्तते तस्यापि लोपः कृतः अत्र। किन्तु अयं लोपः कदा कर्तुं शक्यते इत्युक्ते यदि अयं नुम् नाम नकारः अन्तावयवः भवति चेत् न लोपः प्रातिपदिकान्तस्य पूर्वमुक्तया रीत्या प्रातिपदिकान्त्यस्य नकारस्य लोपः स्यात्। नुमः प्रातिपदिक अनवयवत्वे तु त्रिन् इत्यत्र वा तान् इत्यत्र वा वाजिनन् इत्यत्र वा, यतोहि पूर्वान्तः भवति चेत् नकारान्तो भवति। अयम् अनवयः इत्युक्ते प्रातिपदिकस्य प्रत्ययस्य मध्ये तिष्ठति हेतोः प्रातिपदिकस्य नकारान्तत्वाभावात् अयं नकारस्य लोपः न स्यात् इति दोषः। स्वरश्च न सिद्ध्यति सर्वाणि ज्योतींषि सर्वस्य सुपीदाद्युदात्वन्न प्राप्नोति। नाम अनवयवत्वपक्षे अयं तृतीयः दोषः। स्वरश्च न सिद्ध्यति, उदाहरणं दत्तं सर्वाणि ज्योतींषि सर्वस्य सुपी इति आद्युदात्तन्न प्राप्नोति। नाम सर्वाणि ज्योतींषि अतः वैदिकः प्रयोगः। सर्वं सर्वे सर्वाणि, ज्योतिः ज्योतिषि द्योतिंषि। ज्योतिंषि इत्यस्य विशेषणं भवति सर्वाणि इति। पूर्वोक्तया रीत्या सर्वशब्दात् जस् प्रत्यये शी आदेशे नुमागमे च कृते
सर्वान् इति। अयं नकारः यदि पूर्वान्तः भवति चेत् यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इति न्यायेन अयं नकारोऽपि सर्वशब्दावयवः भवति इति हेतोः प्रातिपदिकावयवो भवति। तथा च सर्वान् इति स्थिते इदानीम् अयं नुं व्यवधायकः न भवति। कुतः न भवति? यदागमन्यायेन यदागमाः यम् उद्दिश्य सर्वशब्दम् उद्दिश्य यः आगमः वीतः नुम् आगमः वीतः सः इत्युक्ते अयम् आगमः तद्ग्रहणेन गृह्यते सर्वशब्दत्वेन गृह्यते इत्युक्ते अयमपि सर्वशब्दावयवो भवति इति। तेन किं भवति? सर्वस्य सुपि नाम सुप्रत्यये परे अजादौ सुप्रत्यये परे सर्वशब्दस्य आदिः उदात्तः स्यात् इति। उदाहरणं तत्र दत्तं यथा सर्वे नन्दन्ति यशसा विलक्षणम् उदाहरणं। सर्वेपि स्वीयेन यशसा नन्दन्ति आनन्दम् अनुभवन्ति। अत्र सर्वे इत्यत्र पूर्वोक्तरीत्या नाम जस् प्रत्ययः परः स्थितिहेतोः सर्वे इत्यत्र आदिहोदात्तः इत्युक्ते सकारोत्तरवर्तिनः अकारस्य आदिदात्तस्वरः। सर्वे नन्दन्ति यशसा इत्यत्र कोऽपि प्रश्ने नास्ति, तत्र आगम प्रसक्तिः नास्ति। किन्तु सर्वाणि ज्योतींषि इत्यत्र तु अयं नुमागमः अस्ति, अयं च अवयवो न भवति। अवयवः न भवति चेत् मध्ये व्यवधायकः अस्ति इति हेतोः तत्र पूर्वोक्तः स्वरः नाम सर्वस्य सुबीतसूत्रनिहितः आद्युदात्तस्वरः न सिद्ध्येत् इति स्वर अप्रवृत्तिरूपः अयं तृतीयः दोषः अनवयत्वपक्षे इति। नत्वञ्च न सिद्ध्यति माशवापाणि व्रीहिवापाणि इति। पूर्वान्ते प्रातिपदिकान्तनकारस्य इति सिद्धं परादौ विभक्तिनकारस्य इति अभक्तेन मो ग्रहणं कर्तव्यम् इति भाष्यम्। अस्य भाष्यस्य मूलं भवति प्रातिपदिकान्तनं विभक्तिषु च इति। अतः अवश्यं तत् सूत्रार्थः अत्र वक्तव्यः। नत्वविधायकेषु सूत्रेषु इदमपि अन्यतमं सूत्रं भवति प्रातिपदिकान्तनं विभक्तिषु च इति। नाम प्रातिपदिकान्ते यः नकारः नुम् सम्बन्धीयः नकारः एवं विभक्त्यवयवश्च यः नकारः एतेषु त्रिषु विद्यमानस्य नकारस्य स्थाने नत्वं भवति इति। आदौ प्रातिपदिकान्ते उदाहरणं यथा माशान् वपति इति। अत्र डुवप बीज संताने इति धातुः। अस्मात् धातोः नाम उपधातोः बहुळमाभीक्ष्ण्ये इति सूत्रेण णिनि प्रत्ययः क्रियते। नाम माश इति उपपदं कर्मवाचकम् उपपदम् एवं वपधातुः णिनि प्रत्ययः। णिनि प्रत्यये इकारणकारयोः अनुबन्धलोपे नाम आद्यस्य नकारस्य अन्त्यस्य इकारस्य च अनुबन्धलोपे इन् इति वर्तते। माश वप् इन् अत उपधायाः इति सूत्रेण उपधावृद्धिर्भवति वाप् इन् नाम माश वापिन्। अस्मात् शब्दात् पुंलिङ्गे प्रथमाद्विवचने अथवा द्वितीयाद्विवचने वा औ प्रत्ययः क्रियते। माशवापिन् औ। इदानीम् अयं नकारः प्रातिपदिकान्ते वर्तते इति हेतोः प्रातिपदिकान्तनं विभक्तिषु च इति सूत्रानुसारेण नत्वं क्रियते तेन माशवापिणौ एवमेव व्रीहिवापिणौ इति। एतावत् प्रातिपदिकान्ते नत्वस्य उदाहरणं भवति माशवापिणौ। एवं विभक्त्यवयवस्य नकारस्य स्थाने नत्वं भवति इत्यस्य उदाहरणं भवति माशवापेण व्रीहिवापेण। अत्र माशवाप जस् एवं पूर्वोक्तरीत्या शि आदेशः माशवाप
इ अनन्तरं नपुंसकलिङ्गे अयं शब्दः स्थितिहेतोः आदौ अत्र माशान् वपन्ति यानि कुलानि इत्यस्मिन् अर्थे कर्मण्यण् इति सूत्रेण अत्र अण् प्रत्ययः क्रियते। तेन किं भवति माश वपु अ अथवा उपधायाः इति सूत्रेण उपधायकारस्य वृद्धिर्भवति माशवाप जस् शि नुमागमे माशवापन् यदि अन्तावयवत्वं तर्हि पूर्वोक्तया रीत्या तत्र प्रातिपदिकणत्वं माशवापाणि क्लीबे इदं नत्वम् इष्टम् अत्र पूर्वोक्तरीत्या अनुमागमः अनवयवत्वपक्षे तु इदं नत्वं न स्यात्। कथमित्युक्ते अयं नकारः प्रातिपदिकावयवोऽपि न भवति। यदि प्रातिपदिकावयवः भवति चेत् पूर्वोक्तया रीत्या माशवापिणौ इत्यादि नत्वं सिद्ध्यति। यदि विभक्त्यवयवः भवति चेत् माशवापेण तृतीय एकवचने तत्रापि एवमेव माशवाप टा टाङस्य गसमिनास्याः माशवाप इन इन इत्यत्र नकारं विभक्त्यवयः तद्वत् माशवापेण तद्वत् अत्रापि स्यात्। किन्तु अत्र किं जातं नायं पूर्वान्तः नापि परादिः अनवयवः इति हेतोः नत्वं न स्यात् इति दोषः प्रदर्शितः। भाष्यकाराः वदन्ति भोः अयं दोषस्तु न लगति इति। पूर्वं दीर्घः न सिद्ध्यति सत्यम् अङ्गीक्रियते न लोप न सिद्ध्यति तदपि अङ्गीक्रियते किन्तु नत्वं न सिद्ध्यति इति हेतोः अत्र पुनः किमपि वचनं कर्तव्यं भवति इति न। कुतः इत्युक्ते क्रियते एतन्यास एव। सूत्रकारैः केवलम् अंशद्वयम् अत्र सूत्रेण उक्तं। प्रातिपदिकान्तस्य नकारस्य णत्वं भवति विभक्त्यवयवस्य नकारस्य णत्वं भवति तावदेव नास्ति। अनयोः द्वयोः पदयोर्मध्ये नुम् इत्यपि वर्तते। अतः अयं नुम् पूर्वान्तः मा भवतु नाम प्रादिरपि मा भवतु नाम किन्तु नुम्त्वेन नाम मध्ये व्यवधायकत्वेन सत्यपि नत्वं सिद्ध्यते। नुमि सति प्रातिपदिकत्वाभावेन नत्वं न स्यादिति शङ्का न। कुतः नुम् ग्रहणमस्त्येव तत् भवता सुष्ठु न दृष्टं। भवतः दृष्टि केवलं प्रातिपदिकान्त विभक्ति तत्रैव अस्ति। अतः एतदर्थं वचनं किमपि न कर्तव्यमेव। नुमः आद्यवयवत्वेन दोषः माशवर्ण इत्यत्र विभक्तिस्तत्त्वात् तत् सर्वम् इदानीं नास्ति। कुतः इत्युक्ते पुनः नुमः उक्तत्वात्। अनन्तरम् एतावत् किं जातं पूर्वं सः दोषः उक्तः नाम नत्वं न स्यादि स तु दोषः परिहृतः स दोषः नास्ति। अनन्तरं चतुर्थः दोषः अनुस्वार अनुस्वारश्च न सिद्ध्यति द्विषन्तपः परन्तपः मोनुस्वारो हलि इत्यनुस्वारः न प्राप्नोति मा भूदेवं नश्चापदान्तस्य झलीत्यनुस्वारो भविष्यति यस्तर्हि न झल्परः वहन्लिहः गौः अभ्रंलिहो वायुः इति भाष्यम्। अत्र भाष्यार्थः किञ्चित् विस्तरेण विवरेते। मोनुस्वारः इति सूत्रं मान्तस्य पदस्य अनुस्वारः स्यात् इति सूत्रार्थः। उदाहरणं यथा हरिं वन्दे नाम हरि इति प्रातिपदिका द्वितीया भक्ते एकवचने सोजसुमडित्या सूत्रेण अम्प्रत्यये कृते हरि अम् इति स्थिते प्रथमयोः पूर्वस्वने सूत्रेण पूर्वस्वरदीर्घे प्राप्ते तद् बाधित्वा तत्सूत्रं बाधित्वा अत्र अमिपूर्वहित सूत्रेण पूर्वे कृते हरिं वन्दे। इदानीं पदान्तः अयं मकारः भवति इति हेतोः अत्र मकारस्य अनुस्वारे कृते हरिं वन्दे इति। इदानीं द्विषन्तपः परन्तपः इत्यत्रापि अयम् अनुस्वारः इष्टः इदं कार्यमिष्टं किन्तु अनवयत्वे न सिद्ध्यति इति। कथम् अत्र द्विषन्तपः परन्तपः इति प्रक्रिया इत्युक्ते द्विषन्तं तापयति इति द्विषन्तपः
नाम तकारान्तः पुंलिङ्गः द्विषत् शब्दः द्विषन् द्विषन्तौ द्विषन्तः द्विषन्तं द्विषन्तौ द्विषतः रिपौ वै रिसपत्नारिद्विषद्वेषणदुर्हृदः इत्यमरकोशः। अतः द्विषन्तं तापयति इति विग्रहे द्विषन्तम् इति कर्मोपपदपूर्वकात् नाम द्विषत् अम् इति कर्मोपपदपूर्वकात् तपधातोः ण्यन्तात् हेतुमदिचैति ण्यन्तात् द्विषत् परयोस्तापेः इति सूत्रेण खच् प्रत्ययः क्रियते। इदानीं प्रक्रिया कथमस्ति? द्विषत् अम् तप् इ ख खच् प्रत्यये ककारचकरणबन्धलोपः। इदानीं खच् प्रत्ययः कृत् प्रत्ययः इति हेतोः अम् इत्यस्य लुक् क्रियते। इदानीं किं जातं? द्विषत् तप् इ अ इति स्थिते तपु इत्यत्र अद उपधायः इति सूत्रेण अकारस्य वृद्धिः। ताप् नेर् अनिटि इति सूत्रेण अनिडाद वार्धादिकपरे नेः लोपः स्यात् निचः लोपः। पुनः इदानीं कथमस्ति? द्विषत् तप् ताप् अ इति स्थिते इदानीम् अरुर्द्विषददन्तस्य मुम् इति सूत्रेण मुम् आगमः क्रियते। अयं मुम् आगमः अत्र किञ्चित् जाग्रते विलोक्यतां। वस्तुतः सिद्धान्ते तु अन्तावयः भवति चेत् नाम द्विषन्त् मुम् मध्ये प्रविश्यति। मध्येनम् अन्त्यादचः परः भवति। शकारोत्तरवर्तीयः अकारः तस्मात् परो भवति इत्युक्ते द्विषम्त्। इदानीं संयोगान्तस्य लोप इति सूत्रेण तकारस्य लोपे द्विषम् तप् अ मोनुस्वारः इति सूत्रेण अनुस्वारः क्रियते चेत् द्विषं तपः अमकारस्थ अनुस्वारे कृते सति द्विषं तपः इति। किन्तु मित् आगमस्य अनवयवत्वे तु अयं मुम् आगमः इत्युक्ते मुमागमसम्बन्धी मकारः कस्य नाम अवयवः न भवति इति हेतोः मोनुस्वारे सूत्रं कदा भवति? मान्तस्य पदस्य। अयम् अवयवे न भवति इति हेतोः पदान्तत्व अभावात् लोपः न स्यात् इति दोषः। अनुस्वारो न स्यात् इति दोषः। तदुपरि शङ्का क्रियते, भोः मोनुस्वारः इति सूत्रेण मास्तु, अत्र किम् अनुस्वारः इष्टः तत्तु सिद्ध्यति। कथमित्युक्ते भौदुक्तरीत्या एव प्रक्रिया स्वीक्रियते। द्विषम् इत्यत्र मकारः अस्ति, तपः इति पार्श्वे तिष्ठतु। द्विषम् इत्यत्र यः मकारः अस्ति तस्य मकारस्य नश्चापदान्तस्य झलि इति सूत्रेण अनुस्वारः कर्तुं शक्यते किल। यतोहि अत्र पूर्वम् अम् आसीत्। नाम प्रत्ययलोपे प्रत्ययलक्षणम् अमन्तत्वं नाम सुबन्धत्वं सुबन्धत्वात् पदं भवति। अतः वक्तुं शक्यते किल चेत् नश्चापदान्तस्य लोपो भवति किल इति न शक्यते। कुतः इत्युक्ते अत्र तु शक्येत वहन्लिहः अभ्रंलिहः इत्यत्रापि अयम् अनुस्वारः इष्टः। यथा दिशन्तपः परन्तपः इत्यत्र इष्टः एवम् अत्रापि इष्टः। किन्तु नश्चापदान्तस्य झलि सूत्रं कदा प्रवर्तते? झलि परे। अत्र द्विषन्तपः इत्यत्र तकार झल् नास्ति शङ्का प्रवर्तेत। वहन्लिहः अभ्रंलिहः इत्यत्र तु न स्यात्। कथम् इत्युक्ते आदौ अभ्रंलिहः इत्यत्र मेघदूते कश्चन श्लोकः अस्ति। तस्य प्रयोगस्य अन्तस्तोयं मणिमयभुवस्तुङ्गमभ्रंलिहाग्राः प्रासादास्त्वां तुलयितुमलं यत्र तैस्तैर्विशेषैः। द्वितीयस्मिन् पादे तुङ्गमभ्रंलिहाग्राः अभ्रंलिहा इति प्रयोगः तत्र अस्ति। अत्र वहंलिहः गौः अभ्रंलिहो वायुः इति। प्रक्रिया एवं भवति। वहं लेढि भुजस्कन्धं लेढि नाम वत्सस्य भुजस्कन्धं लेढि
इत्यर्थे एवं अभ्रम लेढि अभ्रम मेघो वारिवाह मेघ इत्यर्थ अत्र उभयत्रापि वहाभरे लिहः इति सूत्रेण नाम कर्म वह इति वहम इति कर्मोपदपूर्वकात् अभ्रम इति कर्मोपदकर लिह धातोः खश् प्रत्ययः उक्तः वहाभरे लिहः इति खश् प्रत्ययः शित् नाम खकारशकरण शित् भवति यदा शित् भवति तस्य सार्वधातुकसंज्ञा अस्ति तिङ्क्षि सार्वधातुकं शित्वा सार्वधातुकत्वं तेन शप् प्रत्ययः तत्र भवति अदादिगणे अयं धातुः अस्ति लिह धातुः ततः अधिप्रभृतिभ्यः शप इति सूत्रेण तस्य लुक् च भवति इदानीं किं जातं वह लिह् अ अरुर्द्विषददन्तस्य मुम् इति सूत्रेण मुम् वह इति अजन्तमस्ति वहम् अत्रापि अनुस्वारः इष्टः भवदुक्तरीत्या नश्चापदान्तस्य झलि इति सूत्रेण वक्तुं न शक्यते कुतः इत्युक्ते लिह इत्यत्र यः लकारः वर्तते अयन्तु न झल् इति हेतोः अनुस्वारो न स्यात् इति एतावत् द्विषन्तपः इत्यत्र तकारस्य झल् परत्वेन नश्चापदान्तस्य झलि सूत्रेण अनुस्वारस्य सिद्धत्वेपि अत्र नाम वहल्लिहः अभ्रल्लिहः इत्यत्र लकारः झल् भवति इति हेतोः अत्र दोषः अस्ति इति अनुस्वार अनापत्तिः कदा अयं दोषः इत्युक्ते यदा मिदागमः अनवयवो भवति अवयवत्वपक्षे तत्रापि पूर्वान्तत्वे तु साक्षात् तत्र सिद्ध्यति मौनस्वारसूत्रेण सिद्ध्यति अत्र इदानीं तु अनवयत्वपक्षे न सिद्ध्यति इति दोषः एवं शीभाव शीभावश्च न सिद्ध्यति त्रपुणी जतुनी तुम्बुरुणी नपुंसकादुत्तरस्य औङः शीभावो भवति इति शीभावो न प्राप्नोति उकारान्त नपुंसकलिङ्गः त्रपुशब्दः जतुशब्दः तुम्बुरशब्दश्च एतेभ्यः प्रातिपदिकेभ्यः प्रथमाविभक्तिद्विवचने अथवा द्वितीयाविभक्तिद्विवचने वा औ प्रत्ययः क्रियते नाम त्रपु औ नपुंसकाच इति सूत्रेण औ स्थाने शी आदेशः शकारसर्वबन्धलोपः त्रपु इ इदानीम् इकोच विभक्तौ इगन्तस्य क्लीबस्य नुम् स्यात् अजादिविभक्तौ इति सूत्रेण नुम् क्रियते चेत् त्रपुन् इ अट्कुप् सूत्रेण कृते त्रपुणी इति रूपमिष्टम् एवं जतुनी इत्यत्र णत्वं नास्ति किन्तु रुमागमः अत्र कार्यद्वयं प्राप्तं नपुंसकाच इति सूत्रेण नाम त्रपु औ इत्यवस्थायां नपुंसकाच इति सूत्रेण अवस्थाने शी आदेशः प्राप्तः एवं नुमागमो प्राप्तः अत्र परत्वाद् नित्यत्वाच्च नुमागमः एव क्रियते चेत् अयं नुमागमः प्रातिपदिकस्य अवयवः न भवति चेत् इदानीं कथं वर्तते त्रपु पृथक् औ पृथक् नकारः यः वर्तते पूर्वस्यापि अवयवः नास्ति नाम पूर्वान्तावयवोपि नास्ति पराद्यः अपि न भवति इति हेतोः मध्ये व्यवधायकत्वात् नपुंसकाच्च सूत्रार्थः कथमस्ति क्लीबात् अङ्गात् परस्य इत्युक्ते तस्मादित्युत्तरस्य क्लीबादङ्गात् अव्यवहितपरत्वेन यः औकारः अस्ति तस्य स्थाने शी आदेशः नुमि व्यवधाने तु अयम् आदेशः न प्राप्नोति इत्यपि दोषः अनया रीत्या अस्मिन् पाठे मिदागमानाम् अनवयत्वपक्षे प्राप्ताः ये दोषाः ते सर्वेपि विचारिताः आदौ आद्यः दोषः कुण्डानि इत्यादौ दीर्घः न प्राप्नोति द्वितीयः दोषः ताता पिण्डानाम् इत्यत्र नकारलोपः न प्राप्नोति तृतीयः दोषः सर्वाणि ज्योतींषि इत्यत्र आद्युदात्तस्वरः सर्वस्य सुबितसूत्रेण आद्युदात्तस्वरः न प्राप्नोति माशवापाणि इत्यादौ णत्वं न प्राप्नोति एवं वहं लिहः इत्यादौ मौनस्वारसूत्रेण अनुस्वारः न प्राप्नोति
त्रपुणी इत्यादौ नपुंसकाचीसूत्रेण शी आदेशः न प्राप्नोति इति षड् दोषाः उक्ताः। किन्तु तत्र चतुर्थः दोषः यः वर्तते स तु कथंचित् वारितः। नाम सूत्रे नुं ग्रहणं कृतमेवेति हेतोः माशवामण् इत्यादि दोषो नास्ति इति। एतावता तं दोषं यदि परित्यजामश्चेत् अनवयवत्वपक्षे आहत्य पञ्चदोषाः सन्ति इति भगवता भाष्यकृता निरूपितम्। अतः मिदचोन्त्यात् परः इति नियमानुसारेण यः मिदागमो भवति सः न कदापि अनवयवः इति वक्तुं न शक्यते, किन्तु अवयवः एव। स च अवयवः पुनः पूर्वान्तत्वेन भवति वा परादित्वेन भवति वा इति पाठः अग्रे भविष्यति इत्येतावता अलं शम्।